सर्वेभ्यः वार्तावली दर्शकेभ्यः श्रावणी पर्वणः संस्कृत दिवसस्य च भूयो भूयः शुभकामनाः। वार्तावल्याः अभिनवे संस्कृत दिवसावसरीये विशिष्टे हि अंके संस्कृत देवी पादपांशुना सादर सेवया सौभाग्योदयम् अनुभवन् अहं नीतीशः भवतां समेषां हार्दं स्वागतं समाचरामि। संस्कृत सेवायां सोत्साहं तत्पराः प्रियाः दर्शकाः हार्दं नमो राशिं निवेदयामि। अहं गवीश द्विवेदी। दर्शकाः जानन्ति एव भवन्तः यत् श्रावण मासः श्रावणी पर्व च भारतीय संस्कृत्यर्थं कियत् महत्वपूर्णमस्ति इति। यतोहि श्रावणी पूर्णिमा दिनात् प्राचीन कालतः एव वेदाध्ययनस्य शिक्षायाः च नवारम्भः भवति। सत्यं, सहैव श्रावणी पूर्णिमा तिथौ एव उपाकर्मानुष्ठानेन सह संस्कृत दिवसः अपि संपूर्ण देशे विदेशेषु च आचर्यते। समीक्षकाः वार्तावल्याः प्रस्तुतिक्रमे सर्वादौ अवलोकयन्तु ससंस्कृतं सुगीतं च हिन्द्याङ्ग्ल भावानुवाद सहितं सुभाषितम् एतत्। धर्मज्ञं च कृतज्ञं च तुष्ट प्रकृतिमेव च अनुरक्तं स्थिरारम्भं लघुमित्रं प्रशस्यते। धर्म को जानने वाला, कृतज्ञ, संतोषी स्वभाव वाला, अनुरक्त और दृढ़ता पूर्वक किसी कार्य को आरंभ करने वाला बहुत छोटा मित्र भी प्रशंसा के योग्य होता है। Even a young friend who knows the Dharma is grateful, contented by nature, devoted and starts a task with determination is worthy of praise. कार्यक्रमस्य अग्रिमे प्रभागे अधुना जानीमः प्रवाहि वार्ता माध्यमेन देशे विदेशे च घटिताः मुख्यवार्ताः। आम, देश विदेश स्तरीय घटनाभिः सह संस्कृत जगदाश्रिताः वार्ताः अपि एतस्मिन् अंके प्रसारयिष्यन्ते। अवलोकयामः तावत् एताः प्रवाहि वार्ताः। समग्रे देशे सोत्साहम् आचरितं गतं स्वातन्त्र्यदिनं। प्रधानमन्त्री नरेन्द्र मोदी 78तमे स्वातन्त्र्यदिवसस्य अवसरे रक्तदुर्गे राष्ट्रध्वजं समुत्तोलितवान्। एतस्मिन् वर्षे स्वातन्त्र्यदिवसस्य विषयः 47,200 यावत् विकसितः भारतम् इति आसीत्। सहैव विदेशेषु अपि दृष्टिं गतः स्वतन्त्रतादिवसावसरे महानुत्साहः। भारतरत्नेन सम्मानितस्य पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य पुण्यतिथ्यवसरे समग्र देशे अनेकेषां कार्यक्रमाणाम् अभवत् आयोजनम्। प्रधानमन्त्री नरेन्द्र मोदी सदैव अटल इति समाधिस्थले अर्पितवान् श्रद्धाञ्जलिम्। प्रधानमन्त्री नरेन्द्र मोदी इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्यनेन समं सम्भाषितवान्। पश्चिम एशिया क्षेत्रे संघर्षावसानार्थम् उक्तवान्। बन्धकानां मुक्तिम् अथ युद्धविराम विषयम् अवलम्ब्य अभिजाता द्वयोः मध्ये चर्चा। निर्वाचनायोगेन जम्मू कश्मीर हरियाणा इति प्रदेशद्वये अपि आगामि विधानसभा निर्वाचनमवलम्ब्य दिनाङ्कः समुद्घोषितः। मुख्य निर्वाचनायुक्तः राजीव कुमारः सूचितवान् यत् जम्मू कश्मीरे 3 चरणेषु मतदानानि आयोजयिष्यन्ते। इसरो संघटनेन शुक्रवासरे श्रीहरिकोटा स्थिता सतीश धवनान्तरिक्ष केन्द्रात् प्रातः 9:15 परं कृतम् ऐतिहासिकं प्रक्षेपणम्। देश यथाकालम् अवाप्स्यति EOS-8 इत्युपग्रहद्वारा यथापूर्वम् इतोपि समुन्नत प्रविधिना आपत्सूचनाः। संस्कृत दिवसपरं संस्कृत सप्ताहमालक्ष्य देश विदेशेषु निवसन्तः संस्कृत प्रियाः विभिन्नान् सांस्कृतिक संस्कृत कार्यक्रमान् सोत्साहं समाचरन्ति। अवधेयं यत् गतशताब्द्याः 69तमे वर्षे श्रावणी पूर्णिमा दिवसीयं पर्व एतत् संस्कृत दिवसत्वेन समुद्घोषितं सञ्जातं। तावत् सर्वत्र संस्कृत सप्ताहानुगुणं कार्यक्रमाः आयोज्यमानाः आयोजयिष्यमाणाः च। नीतीश, आगामिनं संस्कृत दिवसम् उपलक्ष्य संस्कृतज्ञाः संस्कृतप्रेमिणः च संस्कृतस्य प्रचार प्रसारार्थं विभिन्न स्थानेषु कार्यक्रमान् आयोजयितुं सिद्धाः। एतस्यां दिशि एव प्रयतमानः अस्ति विशिष्टः एकः विद्यालयः अपि। यन्नवे भाजने लग्नः संस्कारो नान्यथा भवेत्। बाल्यकालादेव प्रदत्तः संस्कारः, संस्कृतपरा शिक्षा बालानाम् उज्ज्वलभविष्यनिर्माणे, संस्कृतेः समुन्नयने महत् योगदानं करोति। देशस्य विकासे अपि अद्भुतं योगदानं भवति।
आयान्तु जानीमः कथमस्ति संस्कृताश्रिता विद्यालयीया शिक्षा पद्धतिः। भारतस्य प्राचीनशिक्षाप्रणाली प्रवर्तनेन अथ आधुनिकप्रविधिप्रयोगपुरस्सरं शिक्षणेन एव समाजस्य उत्कर्षः सम्भवः इत्येव अस्ति जीवा पब्लिक् स्कूल् इति विद्यालयस्य सुदृढः विश्वासः। हर बच्चा एक हीरा है, आवश्यकता है उसको तराशने की। कैसे उसको उसकी नेचर के अनुसार एक पर्सनालिटी डेवलप कराई जाए, तो इन्हीं पर जो है जीवा लर्निंग सिस्टम हमने डेवलप किया है और बहुत सफल है। और मैं आशा करता हूँ कि ये पूरे देश में नेशनल एजुकेशन पॉलिसी के साथ साथ ये भी आगे आए और एक ही रोल मॉडल की तरह कार्य करे। प्राचीन भारतीय शिक्षा प्रणाल्यनुगुणं सञ्चाल्यमाने एतस्मिन् जीवा विद्यालये प्रारम्भिक कक्षातः एव लघु लघु बालाः संस्कृतिं च प्रति गौरवान्विताः भवन्तु, संस्कारसम्पन्नाः भवन्तु। तदर्थं व्यावहारिक शिक्षाप्रदाः अनेकविधाः उपक्रमाः समाचर्यन्ते। पिछले साल नमस्ते कैंपेन हमारे स्कूल में की शुरुआत हुई। नमस्ते कैंपेन में यह कुछ नया नहीं बल्कि एक पहल है हमें अपनी संस्कृति से जुड़े रखने की। बालानां समग्र विकासे शारीरिकं, मानसिकं, आध्यात्मिकं त्रयमपि स्वास्थ्यं महत्वपूर्णं स्थानं भजते। तदर्थमपि अत्र विद्यालये प्रतिदिनं ओम उच्चारण योगादीनां च अभ्यासं कुर्वन्ति छात्राः। जीवा की फिलॉसफी से मेरे बच्चों की जीवन शैली में काफ़ी अच्छा बदलाव आया है। जीवा के मंथन प्रोग्राम से एक अभिभावक होने के नाते मुझे काफ़ी फ़ायदा हुआ है। जीवा पब्लिक स्कूल में मॉडर्न एजुकेशन के साथ साथ मॉरल वैल्यूज़ का भी बहुत ध्यान रखा जाता है। जीवा पब्लिक स्कूल जहां अपनी अनेक खूबियों के लिए जाना जाता है, वहीं इसकी दो खूबियां जो इसे दूसरे स्कूलों से भिन्न करती हैं। प्रकृति और बुद्धि टेस्ट यहां हर एक बच्चे का किया जाता है और प्रकृति और बुद्धि टेस्ट के माध्यम से बच्चे अपने विषयों का चयन करते हैं। दिनचर्या पालनं स्वाध्यायानुपालनमिति द्वयमपि भारतीय ज्ञानप्रणाल्याः महत्वपूर्णाङ्गत्वेन अस्ति, यस्य अभ्यासानुगुणं जीवा विद्यालये पठन्तः पठिताः च छात्राः जीवने महत् परिवर्तनम् अनुभवन्ति। जीवा एक ऐसा संस्थान है जिसने मेरी ज़िंदगी में बहुत सारे बदलाव रहे, जिसमें से सबसे महत्वपूर्ण बदलाव जो मुझे लगता है वो स्वाध्याय के थ्रू आया है, जिसमें जीवा ने मेरी मदद की है अपने आप को पहचानने में, अपनी गलतियों को समझने में और फिर उनको सुधार लाने में। इंटरैक्ट क्लब एक वैश्विक पहल है जिसका उद्देश्य समुदाय सेवा है। जीवा इंटरैक्ट क्लब भी सक्रिय रूप से इसमें शामिल है। हम एनजीओ के जरिए असहाय बच्चों से मिलते हैं, उनके लिए क्रियाकलाप आयोजित करते हैं जिसमें वे भी उत्साहपूर्वक भाग लेते हैं। आहार शुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः इति निध्याय विद्यालये पठन्तः छात्राः पाठ्यक्रमे आयुर्वेदानुगुणम् आहारग्रहणज्ञानमपि प्राप्नुवन्ति। हमारे स्कूल में बच्चों की अच्छी जीवन शैली के लिए आयुर्वेद को एक विशिष्ट स्थान दिया गया है। सत्र के प्रारंभ में ही बच्चों का स्कूल द्वारा वात पित्त कफ का टेस्ट कराया जाता है, जिसके अनुसार वो अपना भोजन ग्रहण कर सके। जैसे किसी बच्चे की शारीरिक प्रकृति अगर पित्त है तो उसे मसालेदार भोजन का सेवन नहीं करना चाहिए या कम करना चाहिए। इसके अलावा वो ठंडी तासीर वाले खाद्य पदार्थों का सेवन कर सकता है। एतस्मिन् जीवा विद्यालये एकतः बालाः यत्र प्राचीनां संस्कृतिमूल्याधारितां शिक्षाप्रणालीम् अनुसृत्य संस्कृतिम् अवगच्छन्ति, तत्रैव विद्यालये आधुनिकप्रविधीनां समग्रतः ज्ञानार्जनपुरस्सरं सुसंस्कृताः छात्राः संस्कृतसमाजस्य निर्माणपुरस्सरं भारतस्य भविष्यनिर्माणे अपि योगदानाय भवन्ति संसिद्धाः। कार्यक्रमे अधुना संस्कृतवृत्तप्रस्तुतेः अनन्तरं क्रमः अस्ति संस्कृतसंवादप्रस्तुतेः। तृतीय प्रभागे च संवादः एतस्मिन् क्रमे अस्ति संस्कृताचार्यस्य केन्द्रीय संस्कृत विश्वविद्यालये मुक्तस्वाध्यायपीठस्य निदेशकस्य प्रोफेसर रत्नमोहन झा वर्यस्य।
नमः दर्शकेभ्यः। अद्य वार्तावल्याः साक्षात्कारक्रमे अस्मत्समक्षं राजते केन्द्रीयसंस्कृतविश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य निदेशकः प्रोफेसर् रत्नमोहन झा वर्यः। महोदय, अहं स्वागतं करोमि, अतः भवते नमः च समर्पयामि। नमस्काराः। मुक्तस्वाध्यायपीठस्य निदेशकः भवान्, अथ तत्र विशिष्टं बहु किमपि पाठ्यक्रमादिकं प्रचाल्यते। वस्तुतः अहं ज्ञातुकामः यत् तत्र अध्ययनाध्यापनक्रमः यः अस्ति तस्य वैशिष्ट्यं किम्? वस्तुतः मुक्तस्वाध्यायपीठम् एकं विशिष्टं पीठम् अस्ति, तत्र नास्ति एव संशयः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य मान्यकुलपतिमहोदयानां कल्पनया, तेषां प्रेरणया मुक्तस्वाध्यायपीठं निश्चितरूपेण एकं नूतनं विनूतनं पदक्षेपम् अकरोत्। पूर्वं किं भवति स्म, जनाः पठितुम् इच्छन्ति, परन्तु पठितुम् अवसरः नास्ति। क्वचित् वयोमितिः कारणं, क्वचित् जनानां वैयक्तिकं कारणं, क्वचित् सेवा उद्योगादिकं कारणम्, इत्थं बहुविधानि कारणानि भवन्ति स्म। परन्तु मुक्तस्वाध्यायपीठेन ये पाठ्यक्रमाः आरब्धाः तेन वस्तुतः काचित् क्रान्तिः अभूत् संस्कृताध्ययनक्षेत्रे। इदानीम् अस्माकं पाठ्यक्रमे ये अध्येतारः वर्तन्ते तत्र 8 वर्षादारभ्य 80 वर्षपर्यन्ताः ये केऽपि जनाः संस्कृतं पठितुम् इच्छन्ति सर्वेषां कृते तत्र अवसरः कल्पितः वर्तते। वस्तुतः संस्कृतछात्राः न्यूनाः भवन्ति इति लोके तथा साधारणी मतिः अस्ति। अहं ज्ञातुकामः यत् संस्कृतविश्वविद्यालयाधीनं यदस्ति मुक्तस्वाध्यायपीठं तेन सम्बद्धाः कति छात्राः, कियन्तः वा छात्राः सन्ति? इदानीं वस्तुतः इयं धारणा दूरं गता। संख्यायाः प्रश्नः एव नास्ति। जनाः पठितुम् अवसरं न प्राप्नुवन्ति स्म, तस्मात् संख्यायाः अभावः। इदमिदानीम् अस्माभिः आरब्धे कार्यक्रमे प्रायशः 10,000 छात्राः वर्तन्ते। मुक्तस्वाध्यायपीठं प्रकारद्वयेन संस्कृतस्य अध्यापनं करोति। एकं तु आन्लैन् माध्यमेन करोति, अपरं च आफ्लैन् यदि उच्यते अर्थात् प्रत्यक्षमाध्यमेन अपि अध्यापयति। तच्च यत्र संस्कृतस्य प्रवेशः एव न आसीत् एतावत्पर्यन्तं, तादृश आधुनिकविद्यासंस्थासु यथा IIT, NIT एवं च केन्द्रीयविश्वविद्यालयाः, पुनश्च आयुर्वेदमहाविद्यालयाः, अपि च चिकित्सामहाविद्यालयाः, पुनश्च विधिमहाविद्यालयाः, कृषिमहाविश्वविद्यालयाः, तादृशस्थानेषु अपि संस्कृतस्य अध्यापनं भवति। अस्माभिः प्रशिक्षिताः शिक्षकाः प्रेष्यन्ते, ते तत्र प्रमाणपत्रीयपाठ्यक्रमे अपि च दक्षतापाठ्यक्रमे अहमिकया भागं गृह्णन्तः सन्ति। एतादृशानां संख्या प्रायशः 7,000 इदानीम् अस्ति। अर्थात् मुक्तस्वाध्यायपीठे छात्राणाम् अभावः नास्ति, सद्यः अत्यन्तम् उत्साहेन जनाः आगच्छन्तः सन्ति। वस्तुतः भवान् तु संस्कृतभारत्याः सम्बद्धः सन् अनौपचारिकरूपेण संस्कृतं नाम बहुभ्यः वर्षेभ्यः पाठितवान्, अध्यापितवान्, प्रसारितवान् संस्कृतं विशेषतः। तर्हि अहं वस्तुतः भावत्कः यः अनुभवः अस्ति तम् अनुभवविशेषम् अहं ज्ञातुकामः। अत्यन्तं समीचीनः प्रश्नः भवता उपस्थापितः। वस्तुतः संस्कृतं पूर्वं शास्त्रत्वेन अभिहितम् आसीत्, परन्तु संस्कृतभारत्याः प्रयत्नेन संस्कृतं वस्तुतः भाषात्वम् इति रूपं प्राप्नोत्। संस्कृतमपि जनाः वक्तुं शक्नुवन्ति इति प्रायशः जनेषु धारणा न आसीत्। कुत्रचित् विश्वविद्यालयेषु, महाविद्यालयेषु, उच्चाध्ययनकेन्द्रेषु एव केचन अङ्गुलिगण्याः विद्वांसः लभ्यन्ते स्म, ये संस्कृतेन सम्भाषणं कुर्वन्ति स्म। केचन एव अङ्गुलिगण्याः विद्वांसः संस्कृतेन भाषन्ते स्म। परन्तु संस्कृतभारत्याः प्रयत्नेन न केवलं भारते अपि तु विश्वे इदानीम् एका क्रान्तिः एव आगता अस्ति। संस्कृतं नाम सामान्य दैनन्दिनव्यवहारस्य भाषा इति इदानीं प्रमाणितमस्ति। अहं तत्रापि कार्यम् अकरवं, पूर्णकालिकरूपेण अपि कार्यम् अकरवं। संस्कृतभारत्याः कार्यम् इत्युक्ते विलक्षणं कार्यमस्ति। सः अनुभवः अद्यापि माम् आनन्दयति। यत्र जनाः संस्कृतस्य नामेव न श्रुतवन्तः
तत्रापि गत्वा वयं जनैः सह मिलित्वा सम्भाषणशिबिरस्य आयोजनं कृतवन्तः। न केवलं सम्भाषणशिबिरस्य आयोजनम्, अपि तु जनाः स्वयमेव साहाय्यं कृत्वा धनसङ्ग्रहणादिकं कृत्वा आवासीय प्रशिक्षणवर्गस्य अपि आयोजनं कृतवन्तः। तत्र भाषाबोधनवर्गः, एवं च आवासीय 10 दिनात्मकः शिक्षकप्रशिक्षणवर्गः, इत्थम् अनेकविधवर्गाः अस्माभिः सञ्चालिताः। तत्र छात्राः अपि भवन्ति स्म, बालाः अपि भवन्ति स्म, केचन अध्यापकाः अपि भवन्ति स्म, प्राध्यापकाः अपि आयान्ति स्म। अतः तानि दिनानि अद्यापि मया स्मर्यन्ते। अत्यन्तम् आनन्देन वयं तत्र कार्यं कृतवन्तः। परन्तु किं भवति, संस्कृतभारत्या संस्कृतभाषा अस्ति, संस्कृतभाषां सर्वे पठितुं शक्नुवन्ति, वक्तुं शक्नुवन्ति इति भावः निर्मीयते। भवान् तु सदैव संस्कृतेन व्यवहृतवान्, तदानीम् अनौपचारिकसंस्कृतशिक्षणक्रमे। वस्तुतः यदि कश्चन जनः भवदीयां भाषां संस्कृतां न अवगच्छति स्म, तदानीं कथमिव बोधयति स्म भवान् तं जनम् अथवा तान् जनान् येपि संस्कृतं पठितुकामाः ये भवन्ति स्म? एवं सत्यमेव। तत्र वस्तुतः किञ्चित् क्लेशोपि भवति, अपि च आनन्दोपि भवति स्म। यथा अहम् उदाहरणं वक्तुं शक्नोमि। यदा वयम् आपणेषु किमपि वस्तुक्रयणार्थं गच्छन्तः स्म, तत्रापि संस्कृतेन वक्तव्यम् इति अस्माकं यः सङ्कल्पः आसीत्, तेन संस्कृतेन एव वयं वदन्तः स्म। आपणिकः कदाचित् एकवारं न जानाति स्म, तदा द्वितीयपर्याये उक्त्वा, तृतीयपर्याये उक्त्वा, सङ्केतेन अभिनयेन कदाचित् उक्त्वा अस्माभिः वस्तूनां तत्र सङ्केतः क्रियते स्म। तदानीं सः वस्तु ददाति स्म। मूल्यम् इति वदामश्चेत् प्रायः सर्वासु भाषासु मूल्यम् इति पदमस्ति, सः अवगच्छति स्म। हस्तेन अभिनयं कृत्वा पृच्छामि स्म, तदा सः वदति स्म, तेन अस्माकं व्यवहारः चलति स्म। कियत् वा कति वा एवं पृष्ट्वा। सः कियत् इति पदे तस्य रुचिः आसीत् न वा न ज्ञायते, परन्तु सङ्केतेन सः जानाति स्म यद् एषः मूल्यमेव पृच्छति। एवं तेषु दिवसेषु अस्माभिः रिक्सा यानेन अपि यात्रा क्रियते स्म। तत्र बहुवारं मया अनुभूतं, रिक्सा चालकोऽपि सः मया किं वक्तुम् ईष्यते सः अवगच्छति स्म, भावम् अवगच्छति स्म। भाषायाः ज्ञानं नास्ति इति तु सत्यं। तु एवं बहुविधविषयः भवति स्म। क्वचित् रेलयाने अथवा क्वचित् अन्यत्रापि अस्माभिः सङ्केतेन बहुधा प्रयोगः क्रियते स्म, परन्तु कश्चन तत्र सङ्कल्पविशेषः आसीत्, संस्कृतेनैव वक्तव्यम्। एतस्य मुख्यम् इत्युक्ते, अहं दर्भङ्गायां ललितनारायणमिथिलाविश्वविद्यालये अध्ययनम् अकरवम्। भाग्यवशात् तत्र किञ्चित् कालं मम कार्यक्षेत्रमपि आसीत्, परन्तु केऽपि तत्र अवगन्तुं न शक्नुवन्तः यत् एषः अत्रत्यः जनः अथवा अस्य प्रदेशस्य जनः, केऽपि अवगन्तुं न शक्तवन्तः। यतः मम कदापि मैथिलीभाषायां प्रयोगः न आसीत्, हिन्दीभाषायां प्रयोगः न आसीत्, तस्मात् सर्वे एवमेव चिन्तयन्ति स्म, एषः कश्चन दाक्षिणात्यः अस्ति इति। सत्यं। मम अन्तिमः प्रश्नः, यत् भवद्दिशा के हि संस्कृतपदक्षेपाः भवितुमर्हाः, यद्द्वारा नाम संस्कृता या भाषा अस्ति सा इतोपि तत्र गतिं प्राप्नुयात्? वस्तुतः संस्कृतं केवलं विद्यालयेषु अथवा विश्वविद्यालयेषु न तिष्ठेत्, संस्कृतं लोकम् अवतरेत्। तदर्थम् अस्माकं मानवव्यवहारे ये केऽपि पक्षाः वर्तन्ते, सर्वेषु पक्षेषु संस्कृतस्य उपयोगः भवेत्। अस्माकं या भारतीयज्ञानपरम्परा वर्तते, तत्रपि अस्माभिः निमज्जनं विधेयं चेत् संस्कृतं तेन अपि विकासं प्राप्स्यति। एवमेव अस्माकं जीवनपद्धतिं समीकर्तुं श्रीमद्भगवद्गीता वरदानरूपेण वर्तते। इदानीं भवान् सद्यः एव स्मर्तुं शक्नोति, सा मनुभाकर्वर्या, सा इदानीं तत्र यत् पदकं प्राप्तवती, तत्रापि सा श्रीमद्भगवद्गीतायाः उदाहरणं दत्तवती, उल्लेखं कृतवती, अहं ततः एव प्रेरिता इति। एवं श्रीमद्भगवद्गीता अस्माकम् असङ्ख्यजनानां प्रेरिका वर्तते। श्रीमद्भगवद्गीता भवतु, तथैव रामायणस्य सामाजिकी परम्परा भवतु, अथवा पारिवारिकी परम्परा भवतु। तस्मात् संस्कृतस्य विकासः चिन्तनीयश्चेत् मानवजीवने विविधपक्षाः ये सन्ति,
सर्वेषु अपि पक्षेषु तेषां प्रयोगः भवन्तु, तत्र ये उत्तमाः पक्षाः सन्ति तेषाम् आनयनं भवतु, तेन एव संस्कृतमपि वर्धते, संस्कृतिः अपि वर्धते, समाजः अपि वर्धते, राष्ट्रमपि वर्धते, विश्वमपि वर्धिष्यते निश्चयेन। बहु सम्यक् महोदय, अत्र भवता वार्तावल्यार्थं समयः उपकल्पितः, तदर्थम् अहं भवते धन्यवादान् ज्ञापयामि, पुनरपि नमस्करोमि। धन्यवादाः। शोभनः संवादः। दर्शकाः, अचिरादेव यथा नाम स्वातन्त्र्यदिवसावसरे प्रतिगृहं त्रिरङ्गः उत्तोलितः, तथैव संस्कृतध्वनिः अपि सङ्गीतमाध्यमेन गुञ्जतु प्रतिगृहम्। एतदर्थं तु प्रदर्शयामः हर घर तिरंगा इत्यस्य गीतस्य संस्कृतानुवादम् इह संस्कृत संगीत निर्झरी क्रमे। भारत देश प्राणस्तु नः, गृहे गृहे त्रिरङ्गः, सर्वगृहे त्रिरङ्गः, गृहे गृहे त्रिरङ्गः, सर्वगृहे त्रिरङ्गः। गृहे गृहे त्रिरङ्गः, प्रतिगृहे त्रिरङ्गः। आकाशं प्रापणीयं हि अग्रे आकाशात् गन्तव्यं हि, नवभारतस्य नव्या कथा आकाशमधुना श्रवणीया वै। गर्वोऽस्ति एतत् त्रिरङ्गे, सकलं विश्वं हितं दर्शयामः, अमृतकालमाचरामः, गृहे गृहे त्रिरङ्गमुत्तोलयामः, गृहे गृहे त्रिरङ्गः, सर्वगृहे त्रिरङ्गः। पिंटा झंडा मने मनेगु त्रिवर्णा, सुमधुरं देश प्रेम भावनायुतं संगीतं श्रुत्वा अवश्यं सर्वे अपि भवन्तः आनन्दिताः स्युः। योग्यानां प्रस्तुतीनां प्रदर्शनं वयमत्र वार्तावली कार्यक्रमे करिष्यामः। तावत् संस्कृत सप्ताहावसरे भवन्तः सर्वे अपि संस्कृतानुरागिणः, संस्कृतज्ञाः च अन्यान् अपि संस्कृताय प्रेरयन्तु। रक्षाबन्धन पर्वणि रक्षासूत्रवत् संस्कृत सूत्रे निबद्धाः सन्तः सर्वदा संस्कृताय यतन्ताम्। अस्मान् च आज्ञापयन्तु अग्रिमाङ्कस्य सज्जतायै। नमो नमः। रङ्गः केसरस्य हि वै किम्, रङ्गः एष मम शस्त्रिः वै, रङ्गः एष मम ऊर्ध्वस्वितायाः, रङ्गः एष देशस्य हि बाल्यसज्जा, श्वेतो वै किम्, रङ्गः सत्यस्य, श्वेतरङ्गः एषः शान्तिर्हि वै, श्वेतरङ्गः एषः एकत्वस्यैव, रङ्गः एषः देशस्य हृदिः न्यस्ता, रङ्गो हरितो हि समृद्धस्तु वै, धर्मचक्रं हि विकासस्य तत्, एतैर्हि नियमैरयं निर्मितः, त्रिरङ्गोऽस्माकं प्रियङ्गस्त्रिरङ्गः।